चेन्नूर चेन्नूर इति एदुलाबाद एद्दुलूरु एड्लूरु इति आदिलाबाद इति वदन्ति इदानीं। आदिलाबाद जनपदे मंचिर्याल गोदावरी खनि इति समीपे गोदावरी खनि रामगुंडम समीपे। तत्र किमपि कार्यक्रमः अस्ति वा आचार्य? भागवत सप्ताहः। पुनः अन्यः एकं वा? अन्यः एतत् इदानीमेव एकं अन्यायेन न्यायेन अन्य कार्यक्रमाः भवन्ति। तत्र श्रीपाद श्रीवल्लभ चरित्रं चलति, किन्तु शृंगेरी स्वामिनां कार्यक्रमे न समाप्यते इति उक्तवान् सः महोदय। अहमपि तथैव चिन्तितवान् कथं सम्पूर्णं भविष्यति। सप्ताहमेव पूर्वम् उक्तवान्, सप्ताहः न 15 दिनानि आसन् तत्र, किन्तु तस्यापि कार्यान्तरव्यग्रता जाता इति उक्तवान्। पूर्वं समाप्यते इति उक्तवान्, किन्तु कार्यान्तरव्यग्रता जाता, अतः न शक्यते इति उक्तवान्। अतः मार्गशीर्षपूर्णिमायां वयं कुर्मः। मार्गशीर्षपूर्णिमा किन्तु तदपि अतिक्रम्य भाग्यनगरे अस्माकं उत्सवः भवति। गतवर्षे यथा उत्सवः अभवत् तदा एकं सम्मेलनं भवति डिसेम्बर् 27, 28, 29 तदा कारयिष्यामि। तत्र जनाः भवन्ति, जनानां समक्षे एतदपि एकं कार्यं कारयित्वा गीता जयन्ती मध्ये महोदय, गीता जयन्ती तस्मिन् गीता जयन्ती समयेपि कर्तुं शक्यते, किन्तु गीता जयन्ती मोक्षदा एकादशी अस्ति, अन्यकार्याणि भवन्ति गीता जयन्त्यां। मार्गशीर्षमासे दत्तजयन्ती सन्दर्भेपि कर्तुं शक्यते, किन्तु दत्तजयन्ती सन्दर्भेपि गृहबन्धु इत्युक्ते अग्रजस्य पौत्र्याः विवाहः। कस्य अतः तदानीमपि न शक्यते, तत्र स्थातव्यं भवति इति कृत्वा। अतः उत्सवः प्रतिवर्षम् उत्सवः क्रियते मार्गशीर्ष कृष्णपक्षे भाग्यनगरे। अतः तत्र करिष्यामः। संस्कृतभारती, मल्लिनाथसूरिविद्यापरिषत् इत्यादि साङ्घैः मिलित्वा एकः कार्यक्रमः क्रियते। तत् कार्यक्रमे एतदपि कुर्मः, पुस्तकाविष्कारः। सन्तोषः। अत्र अर्पणं कृतवान् वा? न्यासः वा? द्वारं पिधाय नमस्कारं कुर्वन्ति। समाधवेनाभिमतेनां सख्या समाघवेन अभिमतेन सख्या रत्या च साशंकम् साशंकम् अनुप्रयातः
अंगव्यय प्रार्थित कार्य सिद्धि स्थाण्वाश्रमं हैमवतं जगाम स माधवेन माधवेन इव स माधवेन अभिमतेन सख्या रत्या च साशंकमनुप्रयातः अंगव्यय प्रार्थित कार्य सिद्धिः स्थाण्वाश्रमं हैमवतं जगाम स माधवेन अभिमतेन माधवेन अभिमतः वसन्तः वसंत ऋतुः तस्य इष्टं मित्रं सखा मन्मथस्य सख्या माधवेन अभिमतेन सख्या इत्युक्तेपि मित्रेण इत्यर्थः सख्या इत्युक्ते स्त्री सख्या इत्यप्यर्थः भवति पुरुष सख्या इत्यपि अर्थः भवति सखी शब्दस्य स्त्रीलिंगे सखी सख्यौ सख्यः सख्या सखीभ्यां सखीभिः इति भवति सखी शब्दस्य सखा सखायौ सखायः सखायं सखायौ सखीन् सख्या सखिभ्यां सखिभिः सख्ये सखिभ्यां सखिभ्यः इत्यादि रूपाणि भवन्ति पुंलिंग सखी शब्दस्य अतः स्त्रीलिंग सख्या पुंलिंग सख्या समान प्रयोगेण वयं कार्यं किमपि कर्तुं शक्नुमः सखी शब्दस्य अतः पुंलिंगेपि सख्या भवति सख्या माधवेन अभिमतेन माधवेन रत्या पत्न्या पत्न्या रत्या च सहायिकया साशंकम् अनुप्रयातः यद्यपि प्रयातः कुत्र प्रयातः हिमालय पर्वतं प्रयातः प्रस्थितः साशंकमेव शंका अस्ति किंचित् बाबोय్ इति अन्तः कृतवान् शंकां बहिः प्रकटनं न कृतवान् किन्तु बहिः किं प्रकटितवान् इत्युक्ते अंगव्यय प्रार्थित कार्यसिद्धिः इन्द्रः माम् आज्ञप्तवान् अतः प्राणत्यागमपि कृत्वा अहं कार्यं साधयामि इन्द्रस्य इति मन्मथः चिन्तितवान् मन्मथः चिन्तितवान् अंगव्यय प्रार्थित कार्यसिद्धिः अंगव्ययं कृत्वापि शिवस्य कामं कल्पयामि अंगव्यय प्रार्थित कार्यसिद्धिः कार्यसिद्धिरभवत् तथा आशंसमानः स्थाण्वाश्रमं हैमवतं हिमवति स्थितं हिमवति भवं हैमवतं स्थाण्वाश्रमं जगाम स्थाणोः शिवस्य आश्रमं गतवान् कः मन्मथः तावत्पर्यन्तं स्थाणुः यदा मन्मथः प्रविशति ततः स्थाणुर्भवति तथा अस्माकं कृष्णाराव महोदयस्य तथा उत्साहः अस्ति यदि इदानीमपि भवान् प्रतिपदार्थं ज्ञात्वा कानिचन श्लोकान् पठतु सर्वं देशं जयति गानमप्यस्ति एवं क्रियापि अस्ति बोधन पद्धतिः अपि सम्यक् ज्ञायते अध्यापकत्वकारणेन अतः कांश्चन श्लोकान् बलात् अध्ययनं करोतु सः अपि लोपः न भविष्यति आशीर्वादेन अभवत् इदानीं संस्कृते सम्भाषणम् आगतं आशीर्वादेन दोषः कोऽपि नास्ति
स माधवेन अभिमतेन सख्या रत्या च साशंकमनुप्रयातः अंगव्यय प्रार्थित कार्य सिद्धिः स्थाण्वाश्रमं हैमवतं जगाम। अवगतं वा? अवगतम् आचार्य। अत्र स्थानवाश्रमम् इत्युक्ते स्थाणुः पर्वतमेव स्थाणुः स्थाणु रुद्र उमापतिः। स्थाणुः रुद्रः उमायाः पतिः शिवः। अहं चिन्तितवान् स्थाणुः इत्युक्ते पर्वतमेव, हिमवत्पर्वतमेव स्थाणुः इति। स्थाणुः नाम जडः। जडः इति। शिवलिंगरूपेण तिष्ठति इति कृत्वा सः जडः इति उच्यते। सर्वदा तपसि तिष्ठति इति कृत्वा स्थाणुः न गच्छति। स्थाणुशीलः, स्थाणुः स्थितिशीलः। निरन्तरम् एकत्र अवस्थानमेव तस्य। अवगतम् आचार्य। व्याख्यानं पठामः वा आचार्य? पठति पठति। स इति स मदनः अभिमतेन प्रियेण सख्या सुहृद माधवेन इत्युक्ते वसन्तेन इति वा? वसन्तेन रत्या स्वदेव्या च स्वदेवी रतिः रतिदेवी सा देव्या च साशंकं संकटमापतितमिति। संकटमापतितमिति सभयं। संकटमापतितमिति कष्टमागतम् इति। समयम् अनुप्रयातः सन् प्रस्थितः सन्। अनुप्रयाणम् इत्युक्ते प्रयाणसिद्धता। प्रस्थानं कृतवान्। अनुप्रयातः सन् अन्तः शङ्का अस्ति तस्य, बहिः शङ्कां न प्रकटितवान्। तथा अंगव्ययप्रार्थितकार्यसिद्धिः अंगस्य व्ययेनापि प्रार्थिता कार्यसिद्धियेन येन मन्मथेन मन्मथेन प्रार्थिता कार्यसिद्धिः कर्तव्या एव। कथम् अंगव्ययेनापि? शरीरं दत्वापि कार्यं कर्तव्यम् इति। अंगस्य व्ययेनापि प्रार्थिता कार्यसिद्धिः येन मन्मथेन सः अंगव्यय प्रार्थित कार्यसिद्धिर्मन्मथः। स तथोक्तः इत्युक्ते अंगव्ययेनापि प्रार्थिता कार्यसिद्धिः तेन। अतः येन तथा अंगव्ययेनापि कार्यसिद्धिः प्रार्थिता तथा उक्तः अंगव्यये प्रार्थित कार्यसिद्धिः इति उक्तः। शीर्त्वा मृत्वापि सर्वथा देवकार्यं साधयिष्यामि इति कृतनिश्चयः। शीर्त्वा नाम मृत्वा। शीर्त्वा नाम जीर्णो भूत्वा मरणं प्राप्य वा अहं देवकार्यं साधयिष्यामि, इन्द्रस्य कार्यं साधयिष्यामि इति कृतनिश्चयः। सन्निध्वर्थः। हैमवतं हैमवतं हिमवति भवं तत्र पत्रं दत्तं स्वीकृतवती वा माता? पत्रं जपं करोति। शीघ्रम् उत्तम योग्यवर प्राप्तिर्भविष्यति।
స్థానాశ్రమం माता तस्य पत्नी तस्य पत्नी तस्य స్థాణో రుద్రస్యాశ్రమం జగామ. అవగతం ఆచార్య. अन्यत् पठति वा? समयं अल्पमेव अस्ति आचार्य. अनन्तश्लोकं पुनः आगामि सप्ताहे पठामः आचार्य. किञ्चित् अनुष्ठानं अस्ति. अस्तु अस्तु, शुभं भवतु. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ओम शान्ति शान्ति. धन्यवादः आचार्य.